Please like, share and comment. Like to show your support. Comment below. We would love to hear your thoughts. Share this video with friends who might enjoy it too. Subscribe and turn on notifications so you never miss an update. Your support means a lot for us. Thank you. इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः डॉक्टर गणेश हेगडे। अथ वार्ताः। निर्वाचन आयोगेन उक्तं यत् पश्चिमबंगालराज्ये मतदानस्य द्वितीयचरणे ह्यः सायं पादोन 8 वादनपर्यन्तम् 91.66% मतदानं कृत्वा स्वातन्त्र्यानन्तरं सर्वाधिकं मतदानस्य अभिलेखः कृतः। निर्वाचन आयोगेन विज्ञप्तौ उक्तं यत् विधानसभा निर्वाचनस्य प्रथमचरणस्य मतदानस्य सहभागिता 93.19% आसीत्। द्वितीयचरणात् पश्चात् संयुक्तं मतदानप्रतिशतं 92.47% वर्तते। पश्चिमबंगाल, केरलम, तमिलनाडु, अस्सम इत्येतेषां चतुर्णां राज्यानाम् अथ केन्द्रशासितप्रदेशस्य पुदुचेरीत्यस्य विधानसभा निर्वाचनस्य मतगणना मई मासस्य 4 दिनाङ्के भविष्यति। प्रधानमन्त्री श्री नरेन्द्र मोदी ह्यः उत्तरप्रदेशस्य हरदोई मण्डले 94,550 किलोमीटरात्मकस्य सुदीर्घस्य गंगा एक्सप्रेस वे इत्यस्य द्रुतमार्गस्य उद्घाटनम् अकरोत्। जनसमूहं सम्बोधयन् प्रधानमन्त्री प्रोक्तवान् यत् गंगा माता यथा सहस्राधिकवर्षेभ्यः उत्तरप्रदेशस्य जीवनरेखा अस्ति, तथैव अयं द्रुतमार्गोऽपि प्रदेशस्य विकासस्य नूतन जीवनरेखा भविष्यति। जैसे मां गंगा हजारों वर्षों से यूपी की और इस देश की जीवन रेखा रही है, वैसे ही आधुनिक प्रगति के इस दौर में उनके समीप से गुजरता ये एक्सप्रेस वे ये यूपी के विकास की नई लाइफलाइन बनेगा। केन्द्रीय गृहमन्त्री अमित शाहः अद्यारभ्य लद्दाखस्य 2 दिवसीय यात्रायां भविष्यति। सामाजिकमाध्यम सन्देशे श्री शाहः अवदत् यत् स्वस्य भ्रमणकाले सः बुद्धपूर्णिमायाः अवसरे मई मासस्य प्रथमदिनाङ्के आरभ्यमाणे भगवतः बुद्धस्य पवित्रावशेषाणां प्रथम अन्ताराष्ट्रिय प्रदर्शने भागं ग्रहीष्यति। गृहमन्त्री अवदत् यत् विश्वस्य विभिन्न भागेभ्यः आगताः श्रद्धावन्तः भक्ताः भगवतः बुद्धस्य अवशेषाणां पूजनं करिष्यन्ति। सम्पर्कस्य पर्यटनस्य च प्रवर्धनार्थं रेलमन्त्री अश्विनी वैष्णवः अद्य जम्मूतावी रेलस्थानकात् विस्तारितायाः श्रीनगर-कटरा वन्दे भारत एक्सप्रेस सेवायाः कृते ध्वजं प्रदर्शयति। सम्प्रति श्रीनगर श्रीमाता वैष्णोदेवी कटरयोः मध्ये रेलयानं प्रचलति। अधुना जम्मूतावी पर्यन्तं विस्तारितं वर्तते। अद्य नवदिल्ल्यां रक्षामन्त्री राजनाथ सिंहः अथ तस्य इटली समकक्षः गुइडो क्रोसेटो इत्यनयोर्मध्ये द्विपक्षीय वार्ता सुनिश्चिता वर्तते। ह्यः रक्षामन्त्रालयेन विज्ञप्तौ उक्तं यत् सम्मेलने द्वावपि नेतारौ द्वयोः देशयोः रक्षा सहकार्य सम्बद्धेषु विषयेषु चर्चां करिष्यतः। तेषां विकासशील सुरक्षा परिदृश्यस्य दृष्टौ क्षेत्रीय वैश्विक विषयेषु अपि विचारविनिमयः अपेक्षितः वर्तते। स्वास्थ्यम् एवं परिवार कल्याण मन्त्रालयद्वारा चण्डीगढे अद्यारभ्य जनस्वास्थ्य व्यवस्थासु उत्तमाः प्रतिरूपणीय प्रथाः नवीनताः च इत्यस्मिन् विषये अद्यारभ्य 10मं राष्ट्रिय शिखर सम्मेलनम् आयोज्यते। 2 दिवसीयस्य अस्य शिखर सम्मेलनस्य उद्घाटनं केन्द्रीय स्वास्थ्यम् एवं परिवार कल्याण मन्त्री श्री जेपी नड्डा करिष्यति। विदेशमन्त्री डॉ एस जयशंकरः ह्यः उक्तवान् यत् भारतीय कूटनीतिः राष्ट्रियहितं संवर्धनाय अस्थिर अशान्त वैश्विक परिस्थितौ च राष्ट्रिय लक्ष्याणां सिद्धये पूर्णतया सज्जः वर्तते। सः नवदिल्ल्याम् 11 योजनायाः प्रमुख सम्मेलने भारतीय उच्चायुक्तान्, राजदूतान्, विदेशमन्त्रालयस्य वरिष्ठाधिकारिणश्च सम्बोधितवान्। आईपीएल इति 20-20 क्रिकेट लीग प्रतिस्पर्धायां गतरात्रौ सनराइजर्स हैदराबाद दलेन मुम्बई इंडियन्स दलं 6 स्तोभैः पराजितम्। अद्य सायं 7:30 गुजरात टाइटन्स अथ रॉयल चैलेंजर्स बेंगलुरु दलयोर्मध्ये क्रिकेट प्रतिस्पर्धा निश्चिता वर्तते। इति वार्ताः।